त्र्यम्बकं यजामहे सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ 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 त्र्यम्बकं
त्र्यम्बकं यजामहे सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्षीयमामृतात् ॐ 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 त्र्यम्बकं यजामहे
सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे
सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्र्यं बं बं सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्र्यं बं बं सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्र्यं बं बं सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्र्यं बं बं सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्र्यं बं बं सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्र्यं बं बं सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्र्यं बं बं सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्र्यं बं बं सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्र्यं बं बं सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्र्यं बं बं सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्र्यं बं बं सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्र्यं बं बं
सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्र्यं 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 सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्र्यं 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 सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्र्यं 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 सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्र्यं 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 सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्र्यं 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 सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्र्यं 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 सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्र्यं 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 सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्र्यं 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 सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्र्यं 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 सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्र्यं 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 सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्र्यं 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 सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्र्यं त्र्यं त्र्यं
सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्र्यं बं बं सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्र्यं बं बं सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्र्यं बं बं सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्र्यं बं बं सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्र्यं बं बं सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्र्यं बं बं सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्र्यं बं बं सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्र्यं बं बं सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्र्यं बं बं सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्र्यं बं बं सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्र्यं बं बं सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्र्यं बं बं
सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्र्यं बं बं सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्र्यं बं बं सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्र्यं बं बं सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्र्यं बं बं सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्र्यं बं बं सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्र्यं बं बं सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्र्यं बं बं सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्र्यं बं बं सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्र्यं बं बं सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्र्यं बं बं सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्र्यं बं बं सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्र्यं बं बं
सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्वं हं हं सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्वं हं हं सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्वं हं हं सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्वं हं हं सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्वं हं हं सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्वं हं हं सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्वं हं हं सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्वं हं हं सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्वं हं हं सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्वं हं हं सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्वं हं हं सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्वं हं हं
सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्वं हं हं सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्वं हं हं सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्वं हं हं सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्वं हं हं सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्वं हं हं सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्वं हं हं सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्वं हं हं सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्वं हं हं सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्वं हं हं सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्वं हं हं सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात् ॐ त्र्यम्बकं यजामहे त्वं हं हं सुगन्धिपुष्टिवर्धनम् सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्योर्मुक्ष्यमामृतात्